ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे श्रीलक्ष्मीवल्लभारम्भां मिथुनामुनिमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् ॐ भूः ॐ भवः ॐ स्वः ॐ महः ॐ जनः ॐ तपः ॐ सत्यं तत्सवितृवरेण्यं भर्गो देवस्य धीमहि धियो जनः प्रचोदयात् ओमापोज्यतीरसामृतं ब्रह्मभूर्भवस्वरां शुभाभ्यां शुभे शोभनेभ्यले मुहूर्ते श्रीमहाविष्णुराज्ञया प्रवर्तमानस्याद्य ब्रह्मणः द्वितीयपरार्धेश्वरवराहकल्पे हैवस्वरमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे विनोदक्षिणदिग्भागे श्रीवेङ्कटाचलस्य श्रीहोबलगरुडाचलस्य पूर्वदिग्भागे श्रीरङ्गास्योत्तरदेशे कृष्णाकावेर्योर्मध्यदेशे भगवदालये भगवद्भागवताचार्यचरणसन्निधौ स्फुरवर्तमानेन व्यवहारिकचान्द्रमाणेन प्रभवादि षष्ठिसंवत्सराणां मध्ये स्वस्य श्री विश्वावसनामसंवत्सरे दक्षिणायने शरदृतुवाश्वयुजमासे कृष्णपक्षे षष्ठ्यां वासरः वासरस्तु भानुवासरयुक्तायां शुभनक्षत्रशुभयोगशुभकरणेन मङ्गलविशेषविशिष्टायामस्यां शुभतिथौ अस्य देवदेवस्य भगवतो नारायणस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीयःपुरुषोत्तमस्य इदरो श्रीगिरिक्षेत्रवासिनः श्रीभुनीलासमेत श्री श्रीनिवासस्वामिनः प्रीत्यर्थमश्रीमानहैनमानस्यात्रे सुगोत्रोद्भवस्य झान्सीराणीनाम्न्याः साहगुणमस्यात्रे सुगोत्रोद्भवस्य वेङ्कटसुशीलादेवीनाम्न्याः साहगुणमस्यात्रे सुगोत्रोद्भवस्य लक्ष्मीकुमारीनाम्न्याः साहगुणमस्यात्रे सुगोत्रोद्भवस्य वेङ्कटेश्वररावनामधेयस्य साहगुणमस्यात्रे सुगोत्रोद्भवस्य श्रीनिवासचरणराजीवनामधेयस्य धर्मपत्नी श्रीलतानाम्न्याः साहगुणमस्यात्रे सुगोत्रोद्भवस्य जयशङ्करशर्मानामधेयस्य धर्मपत्नी कमलादेवीनाम्न्याः साहगुणमस्यात्रे सुगोत्रोद्भवस्य हरिकुमारशर्मनामधेयस्य धर्मपत्नी मधुशालिनीनाम्न्याः साहगुणमस्यात्रे सुगोत्रोद्भवस्य राजलक्ष्मीनाम्न्याः साहगुणमस्य आत्रे सुगोत्रोद्भवस्य कुमारात्रेयनामधेयस्य धर्मपत्नी सुब्बहिमबिन्दूनाम्न्याः साहगुणमस्य पराशरगोत्रोद्भवस्य कृष्णकिशोरनामधेयस्य धर्मपत्नी रम्यप्रणीतानाम्न्याः साहगुणमस्य भारद्वाजसुगोत्रोद्भवस्य श्रीकरनामधेयस्य धर्मपत्नी मानसानाम्न्याः साहगुणमस्य भारद्वाजसुगोत्रोद्भवस्य श्रीरामनामधेयस्य धर्मपत्नी अनुराधानाम्न्याः साहगुणमस्य काश्यपसुगोत्रोद्भवस्य वाजालक्ष्मीनाम्न्याः साहगुणमस्य काश्यपसुगोत्रोद्भवस्य शिवप्रसादनामधेयस्य धर्मपत्नी श्रीवल्लीनाम्न्याः साहगुणमस्य हयबालगोत्रोद्भवस्य वेङ्कटरमेशनामधेयस्य धर्मपत्नी श्रीदेवीनाम्न्याः साहगुणमस्य वसिष्ठगोत्रोद्भवस्य शरच्चन्द्रनामधेयस्य धर्मपत्नी निहितानाम्न्याः साहगुणमस्य वल्लट्लगोत्रोद्भवस्य चन्द्रशेखरनामधेयस्य धर्मपत्नी सुब्रह्मण्येश्वरीनाम्न्याः साहगुणमस्य कुलकलगोत्रोद्भवस्य पट्टाभिनामधेयस्य धर्मपत्नी पद्मानाम्न्याः साहगुणमस्य विष्णुगोत्रोद्भवस्य अरुणप्रकाशनामधेयस्य धर्मपत्नी सुनीतानाम्न्याः साहगुणमस्य पुष्पालगोत्रोद्भवस्य आदिशिववरप्रसादनामधेयस्य धर्मपत्नी सत्यवाणीनाम्न्याः साहगुणमस्य नवनन्दलगोत्रोद्भवस्य अञ्जनाप्रियानाम्न्याः साहगुणमस्य विष्णुगोत्रोद्भवस्य ललितम्मानाम्न्याः साहगुणमस्य सबनीलगोत्रोद्भवस्य मालकण्डय्यनामधेयस्य धर्मपत्नी अञ्जम्मानाम्न्याः साहगुणमस्य भविडपल्लगोत्रोद्भवस्य निरञ्जनकुमारनामधेयस्य धर्मपत्नी वेङ्कटदुर्गानाम्न्याः साहकुटुम्बस्य सबान्धवस्य सपरिवारस्य क्षेमस्थैर्घधैर्यवीर्यविजयाभयारोग्य ऐश्वर्याभिवृद्ध्यर्थं मेतरो श्रीगिरिक्षेत्रवासिनः श्रीभुनीलासमेत श्रीनिवासस्वामिनः ऋजुबालारण्ये गोक्षेत्रे गोपूजां करिष्ये।